मन्यो वज्रदायक स ओज पुष्यति विश्वमानुषके साह्यामदा समार्यं त्वया आयुजा सहस्कृतेन सहसा सहस्वता मन्युरिन्द्रो मन्युरेवासदेवो मन्युर्होता वरुणो जातवेदः मन्युं विष ईळते मानुषीर्या पाहिनो मन्यो तपसा सजोषाः अभीहि मन्यो तपसस्तसर् तपसा युजाविजहि शत्रून् अनुत्रः वृत्रः दस्युहाज विश्वावसून्या परात्वन्नः त्वमहिमन्यो अभिभूत्योजा स्वयंभूर्भामो अभिमातिशाः विश्वचर्षणिस्सहुरिस्सः आव नस्मास्तो यप्रतनासु देहि अपागः सन्नपपरे एतो अस्मवक्रत्वा तविषस्य प्रचेतः मन्यो अक्रतुर्जहीलाहं तनोर्बलदेयायमेहि अयन्ते अस्पपमे हिर्वाच प्रति चीनः सहुरे विश्वयः मन्यो वज्रन्नभिमामाववृस्वहना वदस्योन् हृतवोऽद्यापेः अभिप्रेहि दक्षिणतो भवामेधा वृत्राणि जङ्गणा बभूदि जुहोमि ते तरुणन्मध्वो अग्रमुपा उपां सुप्रथमाभिभावाम् त्वया मन्यो सरदमारुजन्तो हर्षमानासो दुषितामरुत्वः तिग्मेषव आयुधा संशिशान अभिप्रयन्त नरो अग्निरूपः अग्निरिव मन्यो दुषितः सहस्रसेनानीन्नः सहुरे हूत एदि हृत्वाय शत्रून् विभजस्व वेद ओजो विमा विमृदो नुदस्वां सहस्वमन्यो अभिमाति मस्मे रुजन् मृणन् प्रमृणन् प्रेहि शत्रून् उग्रन्ते पाजो नन्वारुरुद्रे वशीवसो न यस एकजत्वम् एको बहुना मसिमन्यवीडितो विषं युधयेशं शिशादि अकृत्व रुक्त्वया आयुजा वयं घोषो विजयाय कृण्महे विजय शक्रतन्द्र इवानवब्रवू ओस्माको मन्यो अधिपा भवेह प्रयन्ते नाम सहुरे गृणीमसि विद्मातमुच्यं यत बबूधा अभूत्या सहजा वज्रदायकसहो बिभर्ष विभूत उत्तरम् कृत्वा नो मन्यो सह मेद्येधि महाधनस्य पुरुहूत संसृजी संसृष्टं धनुमभयं समाकृतमस्मभ्यं दत्तां वरुणस्य मन्युः बियं दधान हृदयेषु शत्रव पराजितासो आपानिलयन्तां धन्वरागा धन्वनाजिं जयेम धन्वनां तीव्रा समदो जयेम ओरपकामं कृणोति धन्वना सर्वां प्रतिशो जयेमां शान्ता पृथिवीषु मन्तरिक्षं जोर्नो देव्य अभयन्नो अस्तु सर यक्षाय कुबेराय वैश्रवणाय धनधान्यादि पतये धनधान्यादि समृद्धि मे देहि दाप्याय स्वाहा मम नूतन चलनचित्र प्रारंभोत्सव अंगत्वेन सर्व देवता अनुग्रहे मम कार्येषु सर्वदा श्री लक्ष्मी नरसिंह स्वामिं देवता सहित लक्ष्मी गणेशपति स्वामिं देवता सहित श्री पंचमुख आंजनेय स्वामिं देवता सदा अनुग्रह निर्विघ्नेन परिसमाप्यर्थं मम चलनचित्र प्रेक्षक नेत्र आनंदाख्ये मम सर्व देवता धनम अग्निर धनम वायुर धनम सूर्यो धनम वसुः धनम इंद्रो बृहस्पतिर वरुणम धनमस्नुते वैनतो यशोमम पिबसोमम पद्मप्रिये पद्मिनी पद्महस्ते पद्मालये पद्म दलायताक्षी विश्वप्रिये विष्णु मनूनकूले त्वत्पाद पद्मं మహిషన్ యుధస్వ మనసులో కోరుకు నమస్కారం చేసుకుని మంచిగా హిట్ అవ్వాలని చెప్పి ఇక్కడ స్వామి వారికి అలంకరణ చేయండి. అరుణకిరణ జాలై రంజిత మీరు చెప్పండి. అరుణకిరణై జాలై రంజిత సావకాశ విద్రుత జప వటిక పుస్తక భీతిహస్త ఇతర కరవరాడ్య పుల్ల కలహాల సంస్థ నివసుతు హృదయీ బాల లక్ష్మీ దుర్గా నిత్య కళ్యాణశీల ఓం ఐం హ్రీం శ్రీం శ్రీం హ్రీం క్లీం ఐం సో ఓం హ్రీం శ్రీం
केलरिं असकलरिं सकलरिं स्वयं क्लीं क्लीं श्रीं पवमानस्सुवर्जनः पवित्रेण विचर्षिणिः यः पोता स पुनातु मां पुनन्तु मा देवजनाः पुनन्तु मनवो धिया पुनन्तु विश्व आयवः जातवेद पवित्रवत् जातवेद पवित्रवत् पवित्रेण पुनाहि मां शुक्रेण नारायण शुक्रेण देवदीप्यते अग्ने कृत्वा क्रतु गुम्रणो यत्वे पवित्रवर्चसि अग्ने विदधमन्तरा ब्रह्मतेन पुनीमहे उपाभ्यां देवसवितः पवित्रेण सवेन च यप्पावमानीरद्येति ऋषभिः संवृतगुम्रसं सर्वगं सपूतमस्नाति स्वतितं वात विश्वनां पावमानीर्यो अज्येति ऋषभिः संवृतगुम्रसं सर्वगं सपूतमस्नाति स्वतितं वात विश्वनां सर्वदेवता अनुग्रहे सर्वानुष्ठान देवताभ्यो नमः श्री लक्ष्मी नरसिंहस्वामी देवता सहित श्री उमारामलिंगेश्वर स्वामी देवता सहित पंचमुखांजनेय स्वामी देवताभ्यो नमः अत्यंत आनुकूलिता फलप्रसाद सिद्धिरस्तु व्रतं सुव्रतमस्तु ओम जातवेदसे सुनवाम सोममराति यतो निदहाति वेदः सनः परिषदति दुर्गान् विश्वानादेव सिन्धुं दुरिताचिग्निः तामग्निवर्णां तपसा ज्वलं दीं मयूरोजनीं कर्मफले जुष्टां दुर्गां देवीगं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वं पारयानव्य अस्मान् स्वस्तिभिर्दुर्गानि विश्वा पोष्टपृथ्वी बहुलान उर्मे भवातो गायतनियाय संयोः विश्वानि नो दुर्गः जातवेदस्सिन्दन्न नामातिरितातिपरिषि अग्ने अत्रिवन्मनसा गृह्णानो अस्माकं भोज्यविदातनूनां प्रतनाजतकं सहमानमग्रमग्र्यं हमेव परमासदस्ताद् सन परिषदुर्गानि विश्वाक्षामद्देव अद्रितात्यग्निः प्रत्नोषिकमेज्यो अद्रे सनाशहोदानव्यसस्ति स्वाञ्चा आग्ने तनवं पिप्रियस्व सभ्यञ्चासो भगमायजस्व